ते श्रियो दशरथे शत्रुक्षयो राघवे ऐश्वर्यं नहुषे गति सपवने मानस्त दुर्योधने शौर्यं शान्तनवे बलं हलधरे सत्यं च कुन्ते सुते विज्ञानं विदुरे भवन्तु भवतां कीर्तिस्तनारायणे लक्ष्मीस्ते पंकजाक्षी निवसतु भवने भारती कंठदेशे वर्धन्तं बन्धुवर्गा सकलरिपुगणा यन्तु पातालमूले देशे देशे च कीर्ति प्रसरतु भवतां कुन्दपुष्पेन्दुशुभ्रा जीवतुं पुत्रपौत्रै सकलसुखवृतैर्हायनानां शतं च जीवतुं पुत्रपौत्रै सकलसुखवृतैर्हायनानां शतं च